आज आम्ही आषाढी एकादशी निमित्त आमचं कृष्णाई भजनी मंडळ आम्ही पांडुरंगाष्टकम म्हणतो. महायोग पीठे तटे भीमरथ्या वरं पुंडरीकाय दातु मुनीन्द्रे समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं प्रणितवाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं वृश्चिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं रामवादे करुणावतारं दिगम्बरं पराशरं गोविन्दतस्मात् विरातु वसन्ते ऋतोनाविकोशं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं सुरतो बुधाराकृतं कान्तदेशे श्रीराजिष्टके गुरुरतं श्रीनिवासं शिवं शान्तमीड्यं वरं लोकपालं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं शरच्चन्द्रबिम्बाननं चारुहासं ससत्कुण्डलाकान्तकण्डस्थलाङ्गं जम्बारागबिम्बाधरं कण्डनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं किरीटोज्ज्वलः सर्वदिक्रान्तभागं सूर्यैरर्चितं दिव्यरत्नैरनखैः त्रिभङ्गाकृतिं वर्णमाल्यावतंसं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं विभुवेणुनादं चरन्तं दुरन्तं स्वयं लीलया अजं रुक्मिणी प्राणसञ्जीवनं परं धाम कैवल्यमेकं तुरीयं प्रसन्नं प्रसन्नात्मिनं देवदेवं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं स्वं पाण्डुरङ्गस्य वैपुण्यनये पठन्ते कशितेन भक्त्या च नित्यं भवामो निहिते निर्वातकाले हरेरालयं शाश्वतं प्राप्नुवन्ति हरेरालयं शाश्वतं प्राप्नुवन्ति हरेरालयं शाश्वतं प्राप्नुवन्ति इति श्रीमच्छङ्कराचार्यविरचितं पाण्डुरङ्गाष्टकं सम्पूर्णम्.